स्वागतम् अत्र भवताम्। विद्यानाथेन स्वकीये उपमालक्षणे धर्मतः इति पदं प्रयुक्तम्। तत्र धर्मपदेन गुणक्रियारूपः एव धर्मः अभिप्रेतः। अप्पय्य दीक्षितेन धर्मतः इति पदप्रयोगस्य खण्डनं विधीयते इति पूर्वं प्रतिपादितम्। अग्रेपि दीक्षितेन किमुच्यते इति अद्य प्रतिपाद्यते। अद्य विचारणीयः ग्रन्थः वर्तते ननु सकलकलम् इत्यादौ अपि इति आरभ्य तदनुरोधेन तत्र गुणसाम्य परित्यागः इति यावत् यह चित्रमीमांसा ग्रन्थः स विचार्यते। भवन्तः जानन्ति यत् सकलकलम् इत्यत्र विद्यानाथः श्लेषालङ्कारं स्वीकरोति। इव शब्देन यद्यपि तत्र उपमायाः प्रतिभानं भवति, आभासः भवति, किन्तु श्लेषः तत्र उपमायाः बाधकः वर्तते। एतादृशे स्थले श्लेषस्य उपमादीनां बाधकत्वं रूयकमंखकादिभिः उद्भटप्रभृतिभिश्च सूचितम्। तदेव अत्र अप्पय्य दीक्षितः प्रतिपादयति। तत्र पंक्तिः अस्ति ननु सकलकलम् इत्यादौ अपि गुणसाम्यं चेत् उपमैव स्यात् इति चेत् चेत् इति पर्यन्तं पूर्वपक्षः अस्ति। पूर्वपक्षः वदति, विद्यानाथ पक्षः वदति यत् सकलकलम् इत्यादौ यदि श्लेषभित्तिका भेदाध्यवसायेन गुणसाम्यं स्वीक्रियते न शब्दसाम्यं, तदा तत्र तु उपमा एव स्यात्। श्लेषस्य क्वचिदपि विषयः न स्यात्। अस्माभिस्तु एतादृशे स्थले श्लेषस्यैव स्वीकारः कृतः। अतः यदि गुण रूप धर्मकृतं सादृश्यं यदि अत्र स्वीक्रियते तर्हि तु उपमा एव भवितुम् अर्हति। श्लेषस्य क्वचनपि विषयः न स्यात् इति चेत् शब्दान्तं यद् वाक्यं वर्तते तस्य अर्थः वर्तते। तर्हि अप्पय्य दीक्षितः उत्तरति, खण्डयति, शब्द साम्य मात्रं चेत अपि। स पृच्छति, भवतः मते अत्र गुणक्रियाकृतं साम्यं नास्ति,
पुरचंद्रबिंबयो शब्द साम्य मात्रम वर्तते। सकल कलम इति यह शब्दः स एव समान रूपेण पुरे चंद्रबिंबे च सुधांशुबिंबे च संबध्यते। तर्हि शब्द साम्य मात्रम चेदपि, यदि शब्द साम्य मात्रम एव केवल शब्द साम्यमेव यदि स्वीक्रियते, तथापि तथापि उपमा किमिति न स्यात्। उपमा कथम न स्यात्, अर्थात सकल कलम इत्यत्र उपमा एव स्यात्, न तु श्लेषः। यतो हि भवता उक्तम यत् गुणसाम्यं भवेत् एवं क्रियासाम्यं भवेत्। तर्हि गुणपदेन शब्दोऽपि ग्रहीतुं शक्यते। वैशेषिक दर्शने चतुर्विंशतिः गुणाः सन्ति, तत्र शब्दोऽपि गुणः वर्तते। तो गुणपदेन अन्ये रूपरसादयः आह्लादकत्वादयः यथा गृह्यन्ते, तथा गुणपदेन भवता शब्दोऽपि कथं न गृहीतः। यतो हि शब्देऽपि गुणत्वम् अस्ति। तो शब्द भिन्नाः गुणाः उपमायाः प्रयोजकाः भवन्ति। शब्द रूपः यः गुणः वर्तते स उपमायाः प्रयोजकः नास्ति इति कुलधर्मः किं भवतः वर्तते, कस्यचित् कौलिकः धर्मः भवति। तो भवतः कुलधर्मः वर्तते तर्हि भवतु नाम, किन्तु आलंकारिकाणां यः कुलधर्मः वर्तते स एतादृशः नास्ति। आलंकारिकाणां समूहः शब्दम् अपि गुणं स्वीकरोति, अतः शब्दरूपम् अपि गुणं स्वीकृत्य शब्दरूपगुणस्यापि साम्यं स्वीकृत्य शब्दरूपगुणकृतमपि साम्यं स्वीकृत्य उपमा स्वीक्रियते। अतएव अग्रे उच्यते न हि शब्दान्य गुणादि साम्यम एव उपमा प्रयोजकम्। शब्दात् अन्ये जे गुणाः सन्ति, रूपरसादयः आह्लादकत्वादयः, तेषामेव शब्दात् अन्येषां गुणादीनां साम्यम उपमा प्रयोजकं भवति। न शब्द साम्यम शब्द साम्यम शब्द रूप गुण साम्यम उपमाया प्रयोजकम न भवति इति कुल धर्मः नहि विद्यते। आलंकारिकाणां कौलिकः धर्मः नास्ति। धर्मः अनेक प्रकारः भवति। वर्ण धर्मः भवति, आश्रम धर्मः भवति, तथैव एकस्य परिवारस्य कश्चन धर्मः भवति यः कुलधर्मः उच्यते। तर्हि आलंकारिकाणाम् एष कुलधर्मः नास्ति यत् शब्दसाम्यम् आश्रित्य उपमा न भवेत् इति। आलंकारिकाः अलंकाराणां व्यवस्थां काव्यलक्षण व्यवस्थां च लक्ष्यं काव्यम् आश्रित्य कुर्वन्ति। लक्ष्यानुसारेण ही
लक्षणानि निर्मीयन्ते। अतः कविकुलगुरुः यः कालिदासः तस्य रघुवंशस्य एकः श्लोकः अप्पै दीक्षितेन उद्ध्रियते। तत्र कथ्यते यत् महाकवि कालिदासः शब्दरूपम् अपि गुणम् आश्रित्य उपमां स्वीकरोति। शब्द साम्येपि उपमां स्वीकरोति। रघुवंशस्य स श्लोकः वर्तते, यथा प्रह्लादनाच्चन्द्रः प्रतापात्तपनो यथा तथैव शोभोदन्वर्थो राजा प्रकृतिरञ्जनात्। अत्र दिलीपस्य मन्ये वर्णनं वर्तते। महाकवि कालिदासः कथयति यत् सः दिलीपः अन्वर्थः राजा अभूत्। राजन् शब्दस्य अर्थः वर्तते यः प्रकृतिं रञ्जयति, प्रजाः रञ्जयति। अन्येषु राजसु अन्येषु नृपेषु राजन् शब्दस्य प्रयोगः सार्थकः नास्ति, किन्तु राजन् इति शब्दः अर्थात् राजा इति शब्दः यः दिलीपे प्रयुक्तः स सार्थकः आसीत्। स शब्दः यतः दिलीपे प्रकृतेः रञ्जनम् आसीत्। स प्रजाः रञ्जयति स्म। प्रकृति शब्दस्य अर्थः वर्तते राजा। तर्हि प्रजानां रञ्जनात् स दिलीपः अन्वर्थः राजा अभवत्, सार्थकः राजा अभवत्। अनुगतः वर्तते अर्थः यस्य तादृशः स राजा अर्थात राजपदवाच्यः आसीत्। तत्र उपमा दीयते यथा प्रह्लादनात् चन्द्रः। चदि धातुः आह्लादनार्थे वर्तते, त यः चन्दति आह्लादयति स एव चन्द्रः उच्यते। चदि धातोः रन् प्रत्ययः वर्तते। चन्द आह्लादयति, आह्लाद कारणादेव चन्द्रः चन्द्रपदेन उच्यते। अर्थात चन्द्रस्य चन्द्र इति यत् नाम वर्तते तत् सार्थकं वर्तते। एवं यः प्रतापयति स तपनः सूर्यः उच्यते। सूर्यस्य यन्नाम वर्तते तपनः, स नाम सार्थकः वर्तते, यतः स तपति, प्रतापयति, संतापयति। तो यथा सूर्यस्य नाम तपन इति अन्वर्थकः वर्तते, एवमेव चन्द्रस्य चन्द्र इति नाम यथा अन्वर्थकं वर्तते, तथैव दिलीपस्य राजा इति यत् नाम जातं, राजा दिलीपः, तत् राजा इति पदं यत् नाम वर्तते तत् अन्वर्थकं सार्थकं जातम्। अत्र चन्द्रः एवं तपनः सूर्यः एतद्द्वयं
उपमानत्वेन गृहीतम्। चंद्रोपि उपमानं, तपनः अपि उपमानं वर्तते। उपमेयः वर्तते अत्र राजा दिलीपः उपमेयः वर्तते। तर्हि उपमानोपमेययोः अत्र साधर्म्यं किं वर्तते, साधारण धर्मः कः वर्तते, तो सार्थकं नाम एव साधारण धर्मः वर्तते। यथा चंद्रः सार्थकं नाम बिभर्ति, यथा तपनः सूर्यः प्रतापनात् तपन इति नाम सार्थकं नाम बिभर्ति, तथैव दिलीपः प्रजारंजन कारणात् राजशब्दस्य यः प्रजारंजन रूपः अर्थः वर्तते, तत् राजपद रूपं सार्थकं नाम धृतवान् धृतवान्। अतएव अग्रे अप्पय दीक्षितः लिखति इत्यत्र, इति अत्र अर्थात अस्मिन् पद्ये, यथा प्रह्लादनात् इति पद्ये अनुगतार्थ नाम रूप शब्द साम्ये अपि उपमा दर्शनात्। अनुगतम अनुगतः वर्तते, संबद्धः वर्तते अर्थः, यस्य एतादृशं यत् वर्तते नाम, तन्नाम रूपः यः वर्तते यत्र शब्दः, तस्य शब्दस्य नाम रूप शब्दस्य सार्थक नाम रूप शब्दस्य साम्येपि उपमायाः दर्शनम् महाकवि प्रबंधेषु भवति, महाकवि श्लोकेषु भवति। अतः विद्यानाथेन यत् उच्यते यत् शब्द साम्ये उपमा न भवति, तत् कवि सम्मतम नास्ति, आलंकारिक सम्मतम नास्ति। अतः शब्द भिन्नः एव गुणः उपमायाः प्रयोजकः भवति इति नास्ति नियमः। पुनः अग्रे मंखकादि मतम समालोच्यते अत्र प्रसंगतः। मंखकः कश्मीर देशोद्भवः आचार्यः, स रूय्यकस्य शिष्यः वर्तते। मंखकस्य साहित्यमीमांसा नामकः ग्रन्थः वर्तते। कदाचित् इतिहासे मंखक रूय्यकयोः अभेदः अपि स्वीक्रियते, किंतु अभेदः नास्ति। रूय्यकः शिष्यः, रूय्यकः गुरुः आसीत्, मंखकः शिष्यः आसीत्। अप्पय दीक्षितः वदति कि मंखकादीनां मते श्लेषः यः वर्तते तस्य अलंकार अलंकारांतर रहितः विषयः न उपलभ्यते। यत्र यत्र श्लेषः भवति तत्र तत्र कश्चन अलंकारः आगच्छति एव, क्वचित् उपमा आगच्छति, क्वचित् रूपकं, क्वचित् व्यतिरेकः। अतः तादृशस्थले सर्वत्र कश्चन अलंकारः आगच्छति, श्लेषस्य विविक्तः अलंकारांतरात् भिन्नः स्वतंत्रः विषयः नोपलभ्यते। अतः यस्य विषयः नोपलभ्यते स निरवकाशः विधि अपवादः भवति। अतः श्लेषः अन्येषाम् अलंकाराणाम् अपवादः अस्ति। अतः यत्र श्लेषः भवति
तत्र श्लेषः बाधकः भवति, अन्येषाम् अलङ्काराणाम् अन्ये अलङ्काराः बाध्या भवन्ति। अतः सकलकलम् इति वाक्ये श्लेषः अस्ति, तत्र उपमायाः केवलं भानं भवति, आभासः भवति। अतः तत्र श्लेषः एव स्वीक्रियते इति मंखकादीनां मतम् अनया पंक्त्या प्रतिपाद्यते। किंतु श्लेषस्य अलंकारांतर विवक्त विषया भावेन अलंकारांतरेभ्यः उपमादिभ्यः विविक्तः स्वतन्त्रः यः विषयः स विषयः नास्ति, तस्य विषयस्य अभावेन श्लेषस्य निरवकाशतया बलवत्वेन यः निरवकाशः भवति, अपवादः भवति, स उत्सर्गापेक्षया बलवान भवति। अतः बलवत्वेन अलंकारांतर बाधकत्वात्, अलंकारांतरस्य बाधकत्वात् अर्थात् श्लेषः अलंकारांतरस्य बाधकः भवति। अतः सकलकलम् इत्यत्र उपमा प्रतिभानेपि उपमायाः प्रतिभानं भवति, केवलः आभासः भवति, तस्य ज्ञाने सत्यपि तत्प्रतिभोत्पत्ति हेतुः तस्याः उपमायाः या प्रतिभा भवति, आभासः या भवति, तस्याः उत्पत्तिः हेतुः श्लेषः एव वर्तते। अर्थात् श्लेषः एव तत्र अलङ्कारत्वेन स्वीकरणीयः, न उपमा इति मंखकादिभिः अभ्युपेयते, स्वीक्रियते इति मंखकादीनां मतं वर्तते। तदेव मतं विद्यानाथेन अनुसृतम्। किंतु अत्र कथयति अग्रे अप्पय दीक्षितः ततश्च यथा शब्द साम्यम आश्रित्य उपमा प्रतिभाने तद बाधकत्वं श्लेषस्य। शब्द साम्यम आश्रित्य उपमायाः तत्र प्रतिभानं भवति। तो शब्द साम्येन सकलकलम् इति शब्दस्य साम्येन उपमायाः तत्र प्रतिभानं भवति। एवं मंखकादिभिः एवं च तदनुसारिणा विद्यानाथेन तद बाधकत्वं, तस्याः उपमायाः बाधकत्वं श्लेषस्य वर्तते इति स्वीक्रियते। यथा तथा अत्र श्लेष भित्तिकः अभेदाध्यवसायः वर्तते। सकलकलम् इत्यत्र श्लेषः वर्तते, तेन द्वौ यौ अर्थो प्रतीयेते। तत्र सकलकला साहित्यम एवं च कलकल शब्द साहित्यम कलकल शब्द युक्तत्वं तद्वयोः अर्थयोः अभेदाध्यवसायः अस्ति। तेन द्वयोः अर्थयोः अभेदाध्यवसायेन गुणरूपमपि साम्यम् अत्र भवति। अतः गुणसाम्यम् आश्रित्य अत्र उपमायाः प्रतिभानं भवति। अतः उपमायाः प्रतिभाने सति अत्र उपमायाः एव श्लेषस्य बाधकता स्वीकर्तुं शक्यते इति। अत्र गुणसाम्य परित्यागः कर्तुं न शक्यते। शब्द साम्य सत्वेपि तत्र श्लेष भित्तिका भेदाध्यवसायेन द्वयोः अर्थयोः अभेदात् गुणसाम्यम् अपि यत्र भवति। अतः उपमायाः अपि प्रतिभानं भवतु, उपमापि अलङ्कारः भवतु, अथवा उपमेव अत्र भवतु, उपमायाः एव बाधकत्वं भवतु, श्लेषस्यैव बाध्यत्वं भवतु इति तात्पर्यं। तथा उच्यते तथा श्लेष भित्तिका भेदाध्यवसाय लब्धा भेद गुण साम्य मात्रम। श्लेषः वर्तते भित्तिः आधारः, यस्य
एतादृशः यः वर्तते अभेदाध्यवसायः द्वयोः अर्थयोः अभेदस्य निश्चयः तेन अभेदाध्यवसायेन लब्धः प्राप्तः यः अभेदः अभिन्नः यः गुणः तद गुण रूपम साम्य मात्रम आश्रित्य उपमायाः प्रतिभाने सति पि तद वक्तुम शक्यम अर्थात तत् वक्तुम शक्यम अर्थात श्लेषस्येव बाध्यत्वम उपमायाः एव बाधकत्वं च वक्तुम शक्यम इति कारणात् न तदनुरोधेन न श्लेषस्य बाधकत्वस्य अनुरोधेन तत्र गुणसाम्यस्य परित्यागः कर्तुं न शक्यते। भवतां मते यत्र शब्दसाम्यम् अपि भवतु शब्दसाम्यम् अपि वर्तते एवं शब्दभिन्न अत्र गुणसाम्यम् अपि वर्तते यतो हि श्लेषकारणात् अत्र द्वयो अर्थयो सकल कलम इति शब्दस्य द्वौ अर्थौ कलकल शब्द योगः एवं च सकल कला साहित्यम सकल कला योगः तो द्वयो अर्थयो अत्र अभेदः भवति अतः गुणसाम्यम अपि यत्र वर्तते तो श्लेषोपि भवतु नाम गुणसाम्यात् अत्र उपमापि वक्तुं शक्यते अतः धर्मतः इत्यत्र धर्मपदेन शब्दस्य यः त्यागः कृतः स समीचीनः नास्ति इति स्वीकरणीयम्। तो मंखकादि मतम यद अस्ति रुय्यकादि मतम यत् वर्तते एवं उद्भटस्य यत् मतम वर्तते एतादृश स्थले श्लेषः निरवकाशः भवति यतः अलङ्कारान्तरस्य बाधकः भवति इति यदि तेषां मतं मन्यते तर्हि भवतु नाम किंतु तत्र गुणसाम्यम् अपि स्वीकृत्य उपमायाः स्वीकारे किंचित बाधकं नास्ति। किंच अग्रे स्वयं अप्पय दीक्षितेनापि अन्यैः काव्यप्रकाशादिभिश्च श्लेषस्य अलङ्कारान्तर बाधकत्वं यदस्ति तन्निराकृतं वर्तते यतो हि श्लेषस्य तादृशः विषयः तैः प्रदर्शितः यत्र कश्चिदपि अन्यः अलङ्कारः न भवति अतः निरवकाशत्वम् अस्य निरस्यते तेन निरवकाशत्वेन अपवादत्वम् एतस्य निराक्रियते। तर्हि सकलकलम् इत्यत्र उपमायाः त्यागः उचितः नास्ति उपमा त्यक्तुं न शक्यते भवतु नाम श्लेषोऽपि अङ्गत्वेन किन्तु उपमापि वर्तते इति अप्पय दीक्षितस्य अभिप्रायः वर्तते। एवं धर्मतः इति विद्यानाथ प्रयुक्तस्य शब्दस्य खण्डनस्यावसरे यः ग्रन्थः ननु सकलकलम् इत्यादौ अपि इत्यारभ्य तदनुरोधेन तत्र गुणसाम्य परित्यागः इति यावत् वर्तते यः ग्रन्थः चित्रमीमांसायाः तस्य अभिप्रायः अत्र प्रतिपादितः इति शङ्का।